ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् षट्पञ्चाशत्तमं दशकम्। कालियमर्दने भवदनुग्रहवर्णनम्। रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तिथपन्नगे अमरताडितदुन्दुभिसुन्दरम् वियति गायति दैवतयौवते। नमति यद्यदमुष्यशिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरम् व्यहरथाः करतालमनोहरम्। त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपताववसीदति सन्नताः तदबलास्तव माधवपादयोः। अयि पुरैव चिराय परिश्रुतत्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम्। फणिवधूगणभक्तिविलोकनप्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युतजीवितः त्वयि समर्पितमूर्तिरवानमत्। रमणकं व्रजवारिधिमध्यगम् फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम्। फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाशु विमिश्रितैः समगथा स्वजनैर्दिवसावधौ। निशिपुनस्तमसा व्रजमन्दिरम् व्रजितुमक्षम एव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्धसमन्ततः। प्रबुद्धितात्नथ पालय पालयेद्युदयदार्तरवान् पशुपालकान् अवितुमाशुपपाथ महानलम् किमिह चित्रमयं खलु ते मुखम्। शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान्। इति श्रीमन्नारायणीये कालियमर्दने भवदनुग्रहवर्णनन् नाम षट्पञ्चाशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते।